व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डाक्टर् राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः चलति। पूर्वदिने लोपो व्योर्वलि इति सूत्रं यावत् यद्यपि व्याख्यानं जातं तथापि लोपो व्योर्वलि इति सूत्रस्य भाष्यस्थं यद्व्याख्यानं तन्नैव जातमासीत्। अतः एतस्य सूत्रस्य अथ च वेरपृक्तस्य इति सूत्रस्य च व्याख्यानम् अद्य भवति। लोपो व्योर्वलि इति सूत्रविषये भाष्यकारः कथयति व्योर्लोपे क्वाबुपसंख्यानम् इति वार्तिकग्रन्थः। व्योर्लोपे अर्थात वकार यकार लोपे क्व उपसंख्यानं कर्तव्यम् अर्थात अत्र क्युप प्रत्यये परे एतस्य उपसंख्यानं करणीयम्। इहापि यथा स्यात् कण्डूयतेः अप्रत्ययः इति कण्डूः। अप्रत्ययः इत्युक्ते अविद्यमानः प्रत्ययः अप्रत्ययः अर्थात प्रत्ययस्तु भवति किन्तु तत्र प्रत्ययः न दृश्यते स्रवापहार लोपस्य सत्त्वात्। अतएव अप्रत्ययः इति क्युप्रत्ययः विच् प्रत्ययः णि प्रत्ययः एवं एतेषां प्रत्ययानाम् अत्र ग्रहणं भवति इति कृत्वा अत्र अप्रत्ययः अर्थात् क्युप्रत्ययः तेन कण्डूः इति रूपं भवति। अत्र किं पुनः कारणं न सिद्ध्यति? अत्र कण्डूय इति भवति। कण्डूयकारस्य लोपः न भवितुमर्हति। कथमिति? वल प्रत्याहार घटक वर्णस्य परत्वाभावात्। अतः व्योर्लोपे कौ इत्युपसंख्यानं करोमि। वलि परे भवति, क्वि प्रत्ययेऽपि भवति। तेन अत्र कण्डूयते इति कण्डूः इति भवति इत्येवं रूपेण अत्र चिन्तितम्। किं पुनः कारणं न सिद्ध्यति? वलि इत्युच्यते न च अत्र वलादिं प्रत्ययं पश्यामः। अत्र वलादि प्रत्ययः कश्चन नास्ति कृत्वा अत्र न भविष्यति। तदा पुनः तत्र उत्तरं भवति अयि भो अत्र कण्डूयतेः अत्र क्विप्रत्ययः। तदा अत्र कण्डूय क्युप इत्यवस्थायां बलादित्वं तु भवत्येव क्युप्रत्ययस्य। तर्हि कथं भवान् कथयति बलादि परत्वं नास्ति? ननु चायं क्युवेव बलादि। तदा उच्यते क्युप्रत्यये कृते बलाद्यत्वाभावान् न प्राप्नोति। यतो हि क्युप्रत्यय यदा भवति तर्हि तत्र घटकस्य ककारस्य इकारस्य वकारस्य पकारस्य च लोपः भवति। पकारस्य हलन्त्यमित्यनेन, इकारस्य उद्देश्यं नास्ति इत्यनेन, ककारस्य लशक् तद्धिते इत्यनेन, वकारस्य वेरपृक्तस्य इति सूत्रेण लोपः भवति इति कृत्वा अत्र किमपि न अवशिष्टं भवति। बलादि परत्वभावः अस्माद्धेतोः। अतः अत्र कथम् अत्र यकारस्य लोपः भवितुमर्हेत् इति शङ्का अत्र जायते। क्युलोपे कृते वलाद्यत्वाभावान् न प्राप्नोति।
एवं तर्हि इदमिहि सम्प्रदार्यं क्युब् लोपः क्रियतां यलोपः इति किमत्र कर्तव्यम्? अत्र एका स्थितिः भवति। कण्डूयते इति विग्रहे अत्र कण्डूय इति धातुः भवति। अतः कण्डादिभ्यो यकि कृते सति कण्डूय इत्यस्य धातुसंज्ञा जायते स्नाद्यन्ता धातवः इति सूत्रेण। अत्र यदा क्युप् प्रत्ययः भवति तो कण्डूय क्युप् इत्यवस्थायाम् अत्र क्युप् सर्वापहार लोप प्राप्तिः अथ च यकारस्य लोपे वोर्वल् इति सूत्रेण प्राप्तिः। अतः अत्र प्रश्नः भवति, अत्र क्युप् लोपः भवेत् पूर्वम् आयुष्यत् यकार लोपः स्यात्। एवं तर्हि सम्प्रदार्यं क्युब् लोपः क्रियतां यलोपः किमत्र कर्तव्यम् इति प्रश्नः जागर्ति। तत्र समादधाति भाष्यकारः प्रथमं परत्वात् क्युब् लोपः, अर्थात् क्युब् लोपः तस्य परत्वं वर्तते। यतो हि तादृशलोप विधायकानि यानि सूत्राणि तानि लोपो व्योर्वल् इत्यस्मात् पराणि सन्ति, पश्चात् पठितानि इति कृत्वा पराणि सन्ति। तस्मात् हेतोः परत्वात् अत्र क्युब् लोपः भवति पूर्वम्। तदा उच्यते न केवलं परत्वात् क्युब् लोपः अपितु नित्यत्वादपि वर्तते। कृते यलोपीपि क्युब् लोपः अकृतेपि क्युब् लोपे यलोपे क्युब् लोपः कृताकृत प्रसंगी विधिर्नित्यः इति कृत्वा अत्र नित्यत्वादपि भवितुमर्हति। यलोपस्तु अनित्यः। कथमिति? कृते क्युब् लोपे न भवति, अकृते क्युब् लोपे भवति। अतः कृताकृत प्रसंगी विधिरयं नास्ति। फलतः अत्र यलोपः अनित्यः, क्युब् लोपः नित्यः। नित्यत्वात् परत्वात् च पूर्वं क्युब् लोपः प्राप्नोति। तदा उच्यते नित्यः खल्वपि क्युब् लोपः। अत्र क्युब् लोपः नित्यः वर्तते। कृतेपि यलोपे प्राप्नोति, अकृते प्राप्नोति। नित्यत्वात् परत्वात् च क्युब् लोपः भवति। क्युब् लोपे कृते बलाद्यदाभावात् वलोपः न प्राप्नोति इति कृत्वा अत्र द्योर्लोपे क्वावुपसंख्यानम् इति वार्तिकं करणीयम्। एवं भाष्यकारः विचार्यते। अत्र कश्चन विचारः वर्तते कैयटस्यापि। अतः कैयट ग्रन्थोऽपि अस्माभिः अध्येतव्यः। कण्डूयते अप्रत्ययः इत्यत्र कथयति कैयटः, ननु च कण्वादिभ्यो यक् इत्यत्र नैतेभ्यः क्युप् दृश्यते इत्युक्तम्। तत्कथम् अप्रत्ययः? एवं तर्हि कण्डूम् इच्छति इति क्यजन्तात् क्युप् क्रियते। द्विविधा हि कण्वादयः। तत्र धातुभ्यो यग्विधानात् प्रातिपदिकेभ्यः क्यजादयो भवन्त्येव। तत्र क्यजन्तात् कण्डूय शब्दात् क्युपि कृते वेरप्रत्ययसिति लोपे अतो लोपे च वलः परस्याभावात् यलोपः न प्राप्नोति इति वचनम्। अत्र कैयटः भाष्यकारस्य तात्पर्यं प्रकाशयति। यतो हि कण्डूय शब्दः यगन्तः, कण्डादिभ्यो इति यक् भवति। यगन्तेभ्यः न क्युप् प्रत्ययः भवितुमर्हति। अतः तत्कथम् अत्र भाष्यकारः कथयति कण्डूयतेः अप्रत्ययः। एवं तर्हि एतत्समाधानं किं स्यात्? कैयटः कथयति भाष्यकारस्य अयम् एतदुद्देश्यं नास्ति यत् यगन्तात् कण्डूय शब्दात् अत्र क्युप् प्रत्ययः। यतो हि प्रत्ययान्तात् प्रत्ययः न भवति इति कृत्वा अत्र
तत्र प्रत्ययः न स्यात्। अतः अत्र किं गृह्यते, भाष्यकारः यत् उच्यते तस्य तात्पर्यम् इदमस्ति यत् खण्डादयः द्विविधाः सन्ति, धातवः प्रातिपदिकानि च। तेन कण्डू इति यत् प्रातिपदिकं तेन कण्डूम् इच्छति इति विग्रहे सुपात्मनः क्यचित् सूत्रेण अत्र क्यच् प्रत्ययः तेन कण्डूयति इत्यपि रूपं भवति। ततः कण्डूयति इति कण्डूः एवं रूपेण क्युप् प्रत्ययः भवति। अत्र कण्डूय क्युप् इत्यवस्थायां यकार लोपस्यापि प्राप्तिः, सर्वापहार लोपस्यापि प्राप्तिः। किं भवतु इत्यवस्थायाम् अत्र क्विपि कृते वेरप्रयुक्तस्य इति यलोपे अतो लोपः इत्यनेन अकारस्य लोपे बलः परस्य अभावात् अलोपः न प्राप्नोति इति वचनम्। एवं यलोपः न प्राप्नोति एतदर्थम् अत्र एतद् वचनं करणीयम्। कथमिति वेरप्रयुक्तस्य इति लोपे अतो लोपे च बलः परत्वाभावात्, अतो लोपे अत्र बलः परत्वाभावात् अत्र यलोपः न प्राप्नोति। अतः व्योर लोपे क्वौ उपसंख्यानमिति करणीयम्। यद्भाष्यकारः न चात्र बलादिः इत्युक्तम् तद्विषये अत्र कैयटः कथयति, यद्यपि विशेष्यासंविधानात् तदादिविधेरभावः तथापि संभवमात्रेण एतत् कथितं वर्तते। संभवति हि क्नूतम् इत्यादौ बलादि प्रत्ययः। अत्र अग्रे यद् भाष्यकारस्य कथनं वर्तते, ननु चायं क्युवेव बलादिः, तद्विषये उच्यते अतो लोपस्य चात्र यलोप विधिं प्रति स्थानिवत्व निषेधः। अतो लोपः इति सूत्रेण यः अकारस्य लोपः वर्तते, यलोप विधिं प्रति तस्य अस्थानिवत्वस्य निषेधः भवति। अथ कण्डू शब्दस्य धातुत्वाद् यलोपे कृते परिशिष्टस्य धातु संज्ञा सद्भावात् अतो लोपस्य स्थानिवद्भावात् उवङ् कस्मान्न भवति इत्यपि चिन्तनं जायते। तदा उच्यते अतो लोपस्य स्थानिवद्भावादेव कण्डू शब्दस्य धातुत्वाभावात् उमः अप्रसङ्गः। तस्य स्थानिवत्वे पूर्वस्य धातुत्वं नास्ति। यणादेशस्तर्हि अल्लोपस्य स्थानिवद्भावात् प्राप्नोति। भवतु तस्य क्रियाश्रयः ऊठ करिष्यते। ऊठि च कर्तव्ये नास्ति स्थानिवद्भावः। अनिष्टा आदिष्टा दचः पूर्वत्वात् वकारस्य, अतएव कण्डुवौ कण्डुवः इत्यादि रूपं जायते। अत्र आदिष्टात् अचः पूर्वत्वात् वकारस्य अत्र लोपः न प्राप्नोति इत्युक्तं वर्तते। अत्र वङ् कर्तव्ये नास्ति अल्लोपस्य स्थानिवद्भावः इति चिन्तितम्। यदा तु कण्डू शब्दात् प्रातिपदिकात् विभक्तिः तदा उवङ् न भवति, तेन यणि सति कण्ड्वौ कण्ड्वः इति रूपं जायते। इत्थम् अत्र चिन्तितम्। अग्रे तावत् परत्वात् किं लोपः नित्यत्वाच्च इति यत् कथनं भाष्ये वर्तते, तद्विषये कैयटः कथयति, ननु अकृते अतो लोपे यलोपस्य अप्रसङ्गः तत्र अल्लोपात् अन्तरङ्गत्वात् पूर्वं विलोपेन भाव्यम् इति यलोप किव लोपयोर विप्रतिषेधाभावः। अर्थात् परत्वात् किव लोपः यत् कथनं वर्तते तत्र विप्रतिषेधे परं कार्यम्, अत्र विप्रतिषेधाभावः। तर्हि कथं परत्वात् भवितुमर्हतीति। एवम् अत्र नित्यत्वात् इत्युक्तिः वर्तते भाष्यकारस्य।
एवं तर्हि आर्धात्विके इति विशेषसप्ताम्याश्रयात् पूर्वम् अतो लोपः पश्चात् किमिति भवति विप्रतिषेधः इत्यभिप्रतिपादितं विप्रतिषेधे विषये। इत्थं कैयटस्य व्याख्यानं वर्तते। अग्रे तावत् भाष्यकारः अग्रे चिन्तयन् कथयति एवं तर्हि प्रत्ययलक्षणेन भविष्यति। तात्पर्यं किमस्ति? अत्र क्यों लोपः भवतु न, किन्तु प्रत्ययलोपे प्रत्ययलक्षणेन क्यों प्रत्ययम् आदाय अत्र भवितुम् अर्हति यलोपः न वा इत्यपि चिन्तनीयं भवति। एवं तर्हि प्रत्ययलक्षणेन भविष्यति तदा उच्यते एवं न वक्तव्यम्। कथमिति? वर्णाश्रये नास्ति प्रत्ययलक्षणम्। यत्र वर्णाश्रयः भवति तत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति न प्रवर्तते। अत्र बलादि प्रत्यये परे लोपो व्योर्वल् सूत्रेण यलोपस्य वलोपस्य विधानात् अत्र अयं विधि वर्णाश्रय विधि भवति इति कृत्वा अत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रस्य प्रवृत्तिः न भवितुमर्हति। अतः तथा न वक्तुं शक्यते। यदि वा कानिचित् अन्यानि वर्णाश्रयाणि प्रत्ययलक्षणेन भवन्ति तथा इदमपि भविष्यति। यदि वा अथवा कानिचित् एवं भूतानि अन्यानि वर्णाश्रयाणि कार्याणि वर्तन्ते यानि प्रत्ययलक्षणेन भवन्ति तदा इदमपि भविष्यति। अथवा एतद्विषये किञ्चित् अन्यत् कथयामः। अथवा एवं वक्ष्यामि लोपो व्योर्वलि ततः वेहे, अर्थात लोपो व्योर्वलि वेरपृक्तस्य अत्र योग विभागः भवति। प्रथमः योगः लोपो व्योर्वलि इति, अनन्तरं तत्र योगः वेहे इति। तो लोपे व्योर्वलि इत्यस्य तु तस्सैव अर्थः अत्र भवति। यकारस्य वकारस्य लोपः भवति वलादि प्रत्यये परे। अत्र वेह इत्यस्य किं तात्पर्यम्? वेह इत्यस्य अर्थः भवति व्यन्तयोश्च व्योर्लोपः भवति। वकारान्तस्य यकारान्तस्य च यकार वकारस्य लोपः भवति इति अर्थः भवति। अनन्तरम् अपृक्तस्य इति योगः, अपृक्तस्य च वकारस्य लोपः भवति। अपृक्तस्य लोपः भवति तत्र वेरेव लोपः भवति, अन्यस्य न भवति। एवं यदा क्रियते तदा अत्र दोषः न जायते इति कश्चन कथयति। अत्र भाष्यकारः समाधातः कैयटः एतद्विषये चिन्तयति यदि वा इति भाष्यप्रतीकम् आदाय यदि वा कानिचित् अन्यानि वर्णाश्रयाणि प्रत्ययलक्षणे भवन्ति तथा इदमपि भविष्यति इति भाष्यस्य कथनम्। तत्र कैयटः प्रतिपादयति यथा अतृणेत् इत्यत्र इमागमः, अत्र इमागमः यथा भवति। अग्रे तावत् चिन्तयति एतद्विषये कैयटः ननु यस्य प्रत्ययत्वं निमित्तं वर्णस्तु प्रत्यय विशेषणत्वेन उपादीयते। अर्थात यस्य प्रत्ययत्वं निमित्तं वर्तते वर्णस्तु प्रत्यय विशेषणत्वेन तत्र उपादीयते तद्भवतु प्रत्ययलक्षणेन। यदा अत्र अतृणेत् इत्यत्र इमागमः हलादौ पिति सार्वधातुके परे भवति, तत्र यतोहि हलादौ पिति सार्वधातुकरे विधीयमानः इमागमः अत्र भवति। यलोपस्तु वर्णनिमित्तः नास्ति, अपितु प्रत्ययनिमित्तः वर्तते।
अतः कथम प्रत्ययलक्षणेन स्यात्, अर्थात यलोपः सः वर्णनिमित्तः न प्रत्ययनिमित्तः। एवं क्षम्यताम्, यलोपस्तु वर्णनिमित्तः न प्रत्ययनिमित्तः। यलोपः अत्र वर्णनिमित्तः वर्तते। बलादौ भवति, वलि परे भवति, न तु बलादौ प्रत्यये भवति एव नास्ति किल। तेन यलोपः अत्र वर्णनिमित्तः न प्रत्ययनिमित्तः इति कथम् अत्र प्रत्ययलक्षणस्य आवश्यकता एव नास्ति इत्याशङ्क्य अत्र परिहारान्तरं बहु कथयति। अथवेति, अथवा एवं वक्ष्यामि लोपो व्योर्वण, अर्थात योग विभाग पद्धति अत्र आश्रिता भगवता भाष्यकारेण। वेर प्रकृतस्य इति अयं योगः विभज्यते, वेह इत्येकः योगः तत्र व्योरिति वर्तते। तेन वेरिति प्रत्यय ग्रहण परिभाषया तदन्तस्य ग्रहणं तस्यैव व्योः इति विशेषणं। तेन वकार यकारान्तस्य विप्रत्ययान्तस्य अलोन्त्यस्य लोपः भवति। अर्थात एवं भूतः यह शब्दः वकारान्तो वा भवति यकारान्तो वा भवति, विप्रत्ययान्तस्य, विप्रत्यय प्रत्ययान्तः, तस्य अन्त्यस्य अलः लोपः भवति। तेन कण्डु इति यकारस्य लोपः स्यात्। तर्हि प्रश्नः भवति तत्र क्युप् प्रत्ययस्य आनयनं कथं स्यात्, यदि क्युप् प्रत्ययान्तस्य इति भवान् वदति। तदा उच्यते प्रत्ययलक्षणेन विप्रत्ययान्तत्वम्। अत्र वीति कथनस्य किं तात्पर्यं? वीति कथनेन क्विप् प्रत्ययः, क्विन् प्रत्ययः, ण्wi प्रत्ययः, विच प्रत्ययः एतेषां समेषामपि ग्रहणं भवति इति कृत्वा अत्र वि इति कथनं वर्तते कैयटस्य। अग्रे तावत् पुनः विचारः भवति। अत्र वार्तिककारः पठति वलोपा प्रसिद्धि रुद्भाव वचनम्। वलोपा प्रसिद्ध रुद्भाव वचनात्, अर्थात वलोपस्य अप्रसिद्धि, वलोपस्य अत्र अप्रसिद्धि वर्तते। अश्रेमाणं जीरदानुः, अत्र वलोपस्य अप्रसिद्धि। किं कारणम्? उद्भाववचनात्। अत्र ऊढभाववचनात् छवो षूडनुनासिके च इति ऊठ प्राप्त। तो ऊढभाववचनात् ऊठवचनात्, ऊढवचनात् अत्र उच्यते वलोपस्य अप्रसिद्धिः। आश्रेमाणं जीरदानुः ऊढभाववचनात् अर्थात ऊठ कथनात् छवो षूडनुनासिके च इति ऊठ प्राप्नोति। अत्र एवं अग्रे तावत् उच्यते अतिप्रसंगो वृश्चादिषु, वृश्चादिषु च अतिप्रसंगः भवति। इहा प्रोक्नोति वृश्चनः व्रीहयः वृण इत्यत्र। वृष्ण इत्यत्र वकारः, व्रीडयः इत्यत्र, व्रीहयः इत्यत्र वकारः, व्रण इत्यत्र वकारः। अत्र वकारस्य लोपः अत्र प्राप्नोति। अतः कश्चन एवं भूतः यत्नः करणीयः येन एवं भूतेषु शब्देषु वकारस्य लोपः न प्राप्नुयात्। तदा उच्यते अत्र न दोषः। कथमिति? उपदेश सामर्थ्यात् सिद्धं। भाष्यकारः भवति अत्र ओ वृष्टुच्छेदने इति तत्र वृश्चनः इत्यत्र वृष्टु धातु उपदेशे वकारः वर्तते। एवं व्रीहिः, अत्र व्रीहि शब्दोऽपि सूत्रे समागतः। यथा अत्र व्रीहि शब्दः वर्तते
शेषो बहुव्रीहिः इत्यत्र व्रीहि इति शब्दः वर्तते। एवं व्रण इति शब्दोऽपि तथैव पठितः वर्तते। तो उपदेशसामर्थ्यात् सिद्धम् इति उक्तवान् भाष्यकारः। उपदेशसामर्थ्यात् वृष्यादिषु लोपः न भविष्यति। अग्रे तावत् वार्तिकं भवति, आक्षेपवार्तिकम्। उपदेशसामर्थ्यात् सिद्धमिति चेत् सम्प्रसारण फलादिशेषेषु सामर्थ्यम्। उपदेशसामर्थ्यात् सिद्धमिति चेत् अस्ति अन्यत् उपदेशवचने प्रयोजनम्। उपदेशवचनस्य अन्यत् प्रयोजनं वर्तते। तस्य तत्र चरितार्थत्वाद् उपदेशसामर्थ्यम् अत्र कार्यकरं न भवेन्नाम इति आशयेन इति वदति। अस्ति अन्यत् उपदेशवचने प्रयोजनं। किं प्रयोजनमस्ति? सम्प्रसारण हलादिशेषेषु कृतेषु वकारश्रवणं यथा स्यात्। अत्र उपदेशकथनस्य प्रयोजनं वर्तते सम्प्रसारण विधानम्। द्वित्वे सति हलादिशेष विधानम्। तो सम्प्रसारण विधानाय हलादिशेष विधानाय वकारस्य श्रवणं यथा स्यात् तदर्थम् अत्र वकारस्य उपदेशः आवश्यकः इति कृत्वा उपदेशसामर्थ्यात् सिद्धमिति वक्तुं शक्यते। वृक्णः वृक्णवान् वृश्चति यथा वृश्चति इत्यत्र सम्प्रसारणं भवति। वृक्णः इत्यत्र विव्रश्चिषति अत्र हलादिशेष विषये चिन्तनमस्ति। उच्यते नवा बहिरंगलक्षणत्वात्। नवा एतत् प्रयोजनमस्ति। किं कारणं? बहिरंगलक्षणत्वात्। बहिरंगाः सम्प्रसारण हलादिशेषाः, अन्तरंगः लोपः। लोपः अन्तरंगः, सम्प्रसारण हलादिशेषः बहिरंगः। अतः सिद्धं बहिरंगम् अन्तरंग इति कृत्वा बहिरंगलक्षणत्वात् अत्र वलोपः अत्र भविष्यति। यतो हि बहिरंगाः सम्प्रसारण हलादिशेषः, अन्तरंगः लोपः। अत्र अन्तरंगो लोपः इति विषये कैयटः लिखति। ततश्च अकृतयोरेव सम्प्रसारण हलादिशेषयोः वलोपः प्राप्तः उपदेशसामर्थ्यात् न भवति इति चिन्तयति कैयटः। भाष्यकारः एतस्य विषये तृतीयं समाधानं प्रस्तौति। किञ्च तत् समाधानम्? अनारम्भो वा। अनारम्भो वा पुनर्वलोपस्य न्यायः। अर्थात वलोपस्य अनारम्भः एव न्यायः। तर्हि प्रश्नः भवति, आश्रयमाणं जीरदानुः, अत्र वकारस्य लोपः कथं भवितुमर्हति? अत्र अनारम्भो वा इति विषये किञ्चित् चिन्तनं वर्तते कैयटस्य। कैयटः कथयति, वाग्रहणात् समाधानं वाश्रयमाणम् इत्यत्र आश्रयणीयं, छान्दसत्वात् तत्र ऊठ न भवति इत्युक्तं भवति। वलोपश्चात् प्रत्याख्यायते नवलोपः गौधेरः पचेरन इत्यादौ तस्य उपयोगात् एवं अत्र समाहितवान्। अग्रे तावत् वार्तिक ग्रन्थः भवति आश्रयमाणं जीरदानुरिति वर्णलोपात्। आश्रयमाणं जीरदानु इति छान्दसात् वर्णलोपात् सिद्धं। यतो हि एतौ प्रयोगौ छान्दसौ वर्तेते। अतः अत्र छान्दसत्वात् एव वकारलोपः स्यात्। तदर्थं कस्यचित् आश्रयणस्य आवश्यकता नास्ति इत्युक्तवान् भाष्यकारः। अग्रे तावत् भाष्यग्रन्थः वर्तते। भाष्यग्रन्थः किं? तत्र वार्तिकग्रन्थः यथा संस्फानः गयस्फानः तद्यथा संस्फानः तत्र गयस्फानः इति। अत्र स्फै इति धातुः, तत्र ल्युट् प्रत्ययः यदा अत्र आय आदेशः भवति तदा संस्फायनः इति भवति। यदा आत्वं भवति तदा संस्फानः। एवं गयस्फायनः
तत्र गयस्फायनः गयस्फानः इति एव रूपेण अत्र भाष्यकारेण अत्र कथितं वर्तते। तो इत्थम् एतस्य लोपो विवर्वल इति सूत्रस्य व्याख्यानं भगवता भाष्यकारेण विहितम्। वयं तावत् वैरपृक्तस्य इति सूत्रस्य विषये विचारं कुर्मः। तत्र काशिकाकारः वैरपृक्तस्य इति सूत्रविषये भवति लोपः इति वर्तते। लोपो विवर्वल इति सूत्रात् लोपः इत्यस्य अत्र अनुवृत्तिर्विधीयते। अत्र वेः इति वेः इत्यनेन कस्य ग्रहणम्? तस्य व्याख्यानं कुर्वन् काशिकाकारः वदति वेः इति क्युवादयः विशेषाननुबन्धानान् उत्सृज्य सामान्येन गृह्यन्ते। वे इत्यनेन क्युवादयः विशेषान् अनुबन्धान् उत्सृज्य। यदा णु इत्यत्र णकारानुबन्धः, क्युप् इत्यत्र ककार पकारानुबन्धौ, क्विन् इत्यत्र ककार नकारानुबन्धौ, विच् इत्यत्र चकारानुबन्धः, एतान् सर्वान् अनुबन्धान् विशेषान् अनुबन्धान् उत्सृज्य त्यक्त्वा सामान्येन किम् अवशिष्यते? वि इति अवशिष्यते। अतः सामान्यानेन वेः इत्यस्य ग्रहणं वर्तते। वेरपृक्तस्य लोपः भवति। अपृक्तस्य अपृक्तसंज्ञकस्य वकारस्य लोपः भवति। यथात्र सूत्रं भवति ब्रह्म भ्रूण वृत्रेषु किप्। अर्थात् ब्रह्म उपपद, भ्रूण उपपद, वृत्र उपपद एतेषु उपपदेषु सस्सु यः हन धातुः तस्मात् क्युप् प्रत्ययः भवति। ब्रह्म हन्ति या ब्रह्माणं हन्ति इति ब्रह्मः, भ्रूणं हन्ति इति भ्रूणः। एवं रूपेण अत्र ब्रह्मपूर्वक भ्रूणपूर्वक यः हन् धातुः तस्मात् क्युपि सर्वापहार लोपे ब्रह्महन् भ्रूणहन् स्वादिकारे कृते सति ब्रह्मः भ्रूणः इति रूपं जायते। एवं स्पृशे नुदुके क्विन्, अत्र क्विन् प्रत्ययः अनुदुके अर्थे। यदा अनुदुके उपपदे यदा स्पृश धातुः भवति, यथा घृतं स्पृशति इति घृत स्पृक्, तैलं स्पृशति इति तैल स्पृक्, अत्र स्पृशो नुदुके क्विन् इति सूत्रेण अत्र क्विन् प्रत्ययः। एवं भजोणि अर्थ अर्धभाग पादभाग तुरीय भाग, अर्धम भजते पादम भजते तुरीयम भजते। एवं रूपेण अत्र अर्धभाग अत्र णि प्रत्यय अत्रापि वि इति सिद्ध्यति। अग्रे तावत् प्रश्नः भवति अपृक्तस्य इति किम्? केवलं वेहे इति सूत्रं भवेत्, लोपः इत्यस्य अनुवृत्तिर्भवत्येव, तेन वकारस्य लोपः भवति इति सिद्ध्यति। अत्र अपृक्तस्य इति ग्रहणस्य का आवश्यकता? तदा उच्यते व्रीदृभ्यां विन्। अत्र दर्विः वर्विः इति रूपं भवति। अत्र विन् प्रत्यये यः वि इति वर्तते तद् घटकः इकारः अनुनासिकः नास्ति। तेन विघटकस्य इकारस्य लोपः न भवति। तेन दर्विः वर्विः एवं भूताः प्रयोगाः सिद्ध्यन्ति। अपृक्तस्य चेत् नोच्यते तर्हि अत्रापि वि अवशिष्यते विन् प्रत्यये। तर्हि अत्रापि सम्पूर्णस्यापि वि इत्यस्य लोपः स्यात्। तर्हि दर्विः वर्विः इत्यादि प्रयोगाणां सिद्धिः न भवितुमर्हति इति कृत्वा अत्र अपृक्तस्य इति कथनं वर्तते। एवमेव क्री ग्री श्री श्री जागृभ्यः क्विः प्रत्ययः। अत्रापि जागृभिः ग्रीभिः श्रीभिः श्रीभिः इति एवं भूताः प्रयोगाः सिद्ध्यन्ति।
अत्रापि क्वी प्रत्यय घटकस्य इकारस्य अनुनासिकत्वाभावात् वि इत्येव अवशिष्यते। एतस्यापि वृत्तसंज्ञा नास्ति इति कृत्वा अपृक्तस्य इति विशेषणस्य अभावे अत्र वि इत्यस्य लोपे कृते जागृहि इति प्रयोगः स्यात्, जागृविः इति प्रयोगः न भवितुमर्हेत् इति कृत्वा अत्र अपृक्तस्य इति कथनं वर्तते। तो एवं काशिकाकारः एतस्य व्याख्यानं कृतवान्। भाष्यकारः अत्र व्याख्यानं कया रीत्या विदधाति इति वयं विचारयामः। भाष्यकारः कथयति दर्वि जागृभ्योः प्रतिषेधो वक्तव्यः दर्विः जागृभिः, अर्थात अत्र ग्री दृभ्यां विन इति सूत्रेण ग्री धातोः व्री धातोः विनि प्रत्यये अत्र वि इत्यस्यापि लोपः स्यात्, अतः अनयोः प्रतिषेधः वक्तव्यः। तत्र प्रश्नः भवति किमुच्यते दर्वि जागृभ्योः प्रतिषेधो वक्तव्यः इति यदा अपृक्तस्य इत्युच्यते। जागृभिः इत्यत्र क्री ग्री श्री श्री जागृभ्यः क्विः इति क्वि प्रत्ययः भवति, वृद्धिभ्यां विन इति विन प्रत्ययः भवति। अत्र तु वैरप्रत्यय सूत्रस्य प्राप्तिरेव नास्ति। तर्हि भवान् कथं कथयति दर्विजागृभ्योः प्रतिषेधो वक्तव्यः? प्रश्नः भवति कथं न प्राप्नुयात्? तदा उच्यते दर्विजागृभ्योः प्रतिषेधो वक्तव्यः इति यदा अपृक्तस्य वेः लोपः भवति इति कथनं वर्तते। अत्र तु अपृक्तविः नास्ति, अपृक्तः विः। तदा उच्यते भवति वै किंचित आचार्याः क्रियमाणमपि चोदयन्ति। भवति वै किंचित, तथा भवति, किंतु आचार्याः क्रियमाणमपि चोदयन्ति, अर्थात क्रियमाण विषयेपि ते किंचित कथयन्ति, प्रेरयन्ति। तदवा कर्तव्यम् दर्विजागृभ्योः प्रतिषेधो वा वक्तव्यः, प्रतिषेधो वा वक्तव्यः, विकल्पेन वक्तव्यः। अत्र भाष्यकारस्य यत् कथनं वर्तते आचार्याः क्रियमाणं भवति वै किंचित् आचार्यः क्रियमाणमपि चोदयन्ति, एतस्य किं तात्पर्यम्? कैयटः कथयति यत् सूत्रे क्रियते वस्तु तद आचार्याः चोदयन्ति, अर्थात यत् सूत्रे अपृक्तस्य इति वाच्यम इदं वा इति एव रूपेण यत् सूत्रे कथयन्ति तत् आचार्याः चोदयन्ति, आचार्याः चोदयन्ति, तदेव प्रेरयन्ति, कथयन्ति, प्रतिपादयन्ति। कथं? तदर्थस्य अन्यथा सिद्धत्व प्रतिपादनाय, तदर्थस्य अन्यथा सिद्धत्व प्रतिपादनाय तथा कथयन्ति इति आचार्याः क्रियमाणमपि चोदयन्ति, तस्य तात्पर्यम्। अग्रे तत्र वाक्यविषये चिन्तयति कैयटः। भवति वै किंचित् इति एकं वाक्यम्। जय श्री राम, जय श्री द्वितीयं राम, भवति आचार्याः जय श्री क्रियमाणमपि राम। चोदयन्ति। अत्र अथवा चोदन क्रिया भवति क्रियायाः कर्तृ भवति इति एकं वाक्यम्, अर्थात वाक्यद्वयम् एकं वाक्यं वा इति विषये चिन्तनम् अस्ति। भवति वै किंचित् आचार्यः क्रियमाणमपि चोदयन्ति इति एक तत्र भिन्नं भिन्नं वाक्यम्, अथवा भवत् किंचित् वै भवति आचार्यः क्रियमाणमपि चोदयन्ति इति अत्र द्वितीयं वाक्यम् अथवा एकं वाक्यम् अथवा इत्यनेन वाक्यद्वयम् अत्र चिन्तितम्, वाक्यमेकम् एव कथितं वर्तते।
अथवा चोदनक्रिया भौतक्रियायाः कर्तृभवति इत्येकं वाक्यम् इति कैयटः प्रतिपादयति। अग्रे तावत् वार्तिकग्रन्थः वर्तते वेर्लोपे दर्विजागृभ्योः अप्रतिषेधः अनुनासिकपरत्वात्। अर्थात विलोप विषये दर्विजागृभ्योः यः प्रतिषेधः भवतः कथितः सः प्रतिषेधः न वक्तव्यः अनुनासिकपरत्वात्। वेर्लोपे दर्विजागृभ्योः प्रतिषेधः अनर्थकः प्रतिषेधः इति अप्रतिषेधः। सः प्रतिषेधः अनर्थकः। तर्हि कथम् अनर्थकः? तत्र वी तु वर्तते, वेरप्रयुक्तसूत्रेण वी इत्यस्य लोपस्य कथनं वर्तते? लोपः कस्मान् न भवति? उच्यते अनुनासिकपरत्वात्। अनुनासिकपरस्य विशब्दस्य ग्रहणम्। अर्थात् द्विघटका यः इकारः यत्र अनुनासिकः तादृशस्य विघटकस्य वकारस्य लोपः भवति इत्यर्थः। अन्यथा लोपः कथं प्रसज्येत? अपृक्तस्य इति पदस्य तत्र सत्त्वात्। वीत्यस्य अपृक्तत्वं तदैव भवति यदा वीति घटकः यः इकारः तस्य लोपः स्यात्। लोपः कथं भवेत्? यदा सः इकारः अनुनासिकः स्यात्। अतः अनुनासिकपरत्वात् अनुनासिकपरस्य विशब्दस्य ग्रहणं न च अत्र अनुनासिकपरः विशब्दः शुद्धपरः च अत्र विशब्दः। शुद्धपरः अर्थात् अननुनासिकः विशब्दः वर्तते। फलतः अत्र इकारस्य लोपः नास्ति। लोपाभावे अपृक्तत्वं नास्ति। अपृक्तत्वाभावात् लोपाभावः। तेन दर्भिः एवं भूतः प्रयोगः सिद्ध्यन्ति इत्यर्थः। अग्रे तावत् अत्र आक्षिप्यते भाष्यकारेण यदि अनुनासिकपरस्य विशब्दस्य ग्रहणम् इत्युच्यते घृतस्पृक् दलस्पृक् अत्रापि न प्राप्नोति। न हि एतस्मात् विशब्दात् अनुनासिकं परं पश्यामः। अतः अत्रापि न भवेत्। नाम घृतस्पृक् दलस्पृक् इत्यस्य सिद्धिर्न स्यात्। जो घृतस्पृक् अत्र क्योन प्रत्ययः वर्तते तदा उच्यते अनुनासिकपरत्वात् इति नैवं विज्ञायते। अनुनासिकः परः यस्मात् सः अयम् अनुनासिकपरः अनुनासिकपरत्वात्। अर्थात् अनुनासिकपरत्वात् इत्यस्य व्याख्यानं यद् भवान् जानाति अनुनासिकः परः यस्मात् सः अयम् अनुनासिकपरः तस्मात् अनुनासिकपरत्वात् इति एवं व्याख्यानम् एतस्य नास्ति। तर्हि कीदृशं व्याख्यानं? कथमर्थी? अनुनासिकः परः अस्मिन्। अनुनासिकः परः अस्मिन् सः अयम् अनुनासिकपरः। अर्थात् अत्र पंचम्यन्तेन पदेन अन्य पदार्थस्य ग्रहणं नास्ति। अपितु सप्तम्यन्तेन अन्य पदार्थेन वचनेन अन्य पदार्थस्य ग्रहणं भवति। अनुनासिकः परः अस्मिन् सः अनुनासिकपरः तस्मात् अनुनासिकपरत्वात्। एवमपि प्रियदर्विः अत्रापि प्राप्नोति। अत्र कथं भवितुमर्हति? उच्यते असिद्धः अत्र अनुनासिकः। अत्र अनुनासिकः असिद्धः। अर्थात अत्र दर्वीत्यत्र विघटकः यैकारः सः अनुनासिकः नास्ति। अतः अत्र असिद्धः अनुनासिकः। एवमपि धात्वन्तस्य प्रतिषेधः वक्तव्यः। इवि दीवि धीवि अत्र सर्वत्रापि धात्वन्तस्यापि इकारस्य प्रतिषेधः वक्तव्यः। तेन इन्वति दिन्वति धिन्वति इति प्रयोगाः भवन्ति अत्र इत्यपि चिन्तयति। उच्यते धात्वन्तस्य चार्थवत् ग्रहणम्। अर्थवतः विशब्दस्य ग्रहणम् न धात्वन्तः अर्थवान्। तात्पर्य किं भवति?
धात्वन्तस्य च अर्थवत् ग्रहणात् अर्थवन्तः विशब्दस्य ग्रहणं धातु विषय यः अर्थवान् वि भवति तस्य ग्रहणं भवति न धात्वन्तः अर्थवान् धात्वन्तः यः विशब्दतः अर्थवान् नास्ति अतः तस्य ग्रहणम् अत्र न भवति वस्य अनुनासिकत्वात् सिद्धम् अथवा वकारस्यैव इदम् अनुनासिकस्य ग्रहणं यस्य वकारस्य ग्रहणं भवति सः वकारः अनुनासिकः भवेत् तस्य ग्रहणं भवति कथं सन्ति हि यणः सानुनासिका निर्नुनासिकाश्च यण प्रत्याहार घटकाः वर्णाः रेफं विहाय रेफा अनुनासिका न भवति किन्तु यण वर्णे यावाला एतेषाम् अनुनासिकत्वं वर्तते अनानुनासिकत्वं वर्तते तेन अत्र सानुनासिकाः ये यणः सन्ति तेषां ग्रहणं भवति तत्र निरनुनासिकानां ग्रहणं भवति इति एवं रूपेण अत्र चिन्तनं वर्तते तेन अपृक्तस्य अनुनासिकस्य वकारस्य अत्र लोपः भवति इति चिन्तनीयम् इत्थम् अतीव शोभनतया एतस्य सूत्रस्य व्याख्यानं भगवता भाष्यकारेण विहितम् अत्र विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।